पञ्चाङ्गम् अस्माकं प्रदेशे यथा परिवर्तयामः तथा मार्गः प्रातः मया उक्तः। इदानीं लग्नानयनम् कठिनास्ति कथम् तात्कालिक सायनभागसूर्यः कार्यः तथा तद्गतभोग्यभागाः 15-14 श्लोकसङ्ख्या यादेश्यकान् श्रीयोदयघ्ना विगताकरामैः लब्धं यशोध्यं घटिकावलेभ्यः यादेश्यकान् राश्युदयान् ततश्च शेषं यत्रामगुणं विभक्तम् अशुद्धराशे हृदयेन लब्धम् अशुद्धशुद्ध अजमुखेषु हेषु हीनं युतं तद्धि भवेद्विलग्नं स्पष्टं स्वदेशे अयनभागहीनम्। भावेष्वेषु हि मुख्यता तु वपुषः 12 भावाः सन्ति। तत्र मुख्यः भावः कः? वपुः देहः नाम लग्नम्। भावेष्वेषु हि मुख्यता तु वपुषः लग्नभावस्य प्राधान्यं वर्तते। जन्मसमये यः राशिः पूर्वस्मिन् क्षितिजे स्पृष्टः सः राशिः लग्नम्। तस्य यः भागः स्पृष्टः तत्र भागकला विकलादि स्फुटः ज्ञेयः। पूर्वं तु लग्नानयनं मया प्रोक्तं। सामान्यतया लग्नसाधनं पूर्वं कृतं वर्तते, स्मर्यते? कृतं वर्तते इति वा स्मरणं भवेत्। किं कृतम् इति अनन्तरं किं कृतं कथं कृतमिति स्मर्यते वा न चिन्तनं कृतं ಲಗ್ನಾನಯನ ಮೊದಲು ಮಾಡಿದ್ದೇವೆ, ಹೇಗೆ ಮಾಡಿದ್ದೇವೆ ಅಂತ ಗೊತ್ತಿಲ್ಲ, ಅಂದ್ರೆ ಹೇಗೆ ಮಾಡುವುದಂತ ಗೊತ್ತಿಲ್ಲ, ಅದು ತೊಂದರೆ ಇಲ್ಲ, ಮಾಡಿದ್ದೇವೆ ಅಂತ ಅದು ಅಂತ ಹೇಳಿದೆ. लग्न साधनार्थं मया उक्तं सायनग्रहः अपेक्षते। अत्र लग्न साधनार्थं केवलं रविः, यतः रविः इष्टसमयं द्योतयति। इष्टसमयः नाम शुभसमयः इति न, इष्टः नाम कश्चित् जनसमयः, कश्चन समयः। तात्कालिक सायन भाग सूर्यः कार्यः तद्गत भोग्य भागाः अनर्थं 15-16 श्लोकं मुख्यः विषयः परीक्षादृष्ट्या च। यद्यपि जन्मकालक स्फुटाः ग्रहाः साधिताः सन्ति, स्फुटाः ग्रहाः साधिताः एव अस्ति खलु सन्ति, तत्र रवेः अपेक्षा लग्नसाधनार्थं सः सायनभागसूर्यः कार्यः, सः सायनभागः कार्यः अयनभागयुक्तः अयनभागैः सहितः अयनांशैः सहितः कार्यः नाम सायनसूर्यः कर्तव्यः। इदं लग्नसाधनम् उभयथा भवितुमर्हति प्रकारद्वयेन। सायनरवेः भोग्यांशैः लग्नसाधनम्, सायनरवेः भुक्तभागैः लग्नसाधनम् इति प्रकारद्वयेन लग्नसाधनं कर्तुं शक्यते। लग्नं नाम पूर्वक्षितिजे यस्य राशिः स्पर्शः सः राशिः लग्नम्। जन्मसमयः नाम रविरेव, रवेः एव रवेः उदयादेव कालप्रवृत्तिः। तर्हि रव्युदयसमये समयः शून्यघटीङ्ग, ततः परं रवेः गमनानुगुणं घटेः नाम घटीनां वर्धनं भवति। तर्हि रविः समयं द्योतयति। इदानीमत्र रविः इति प्रकल्प्यते। उदयात् कालस्य गणनारम्भः, तर्हि उदयाद् रवि स्थानपर्यन्तं कालः
तत्र प्रकल्प्यते। इष्टसमयः नाम सूर्योदयबिन्दो अथवा सूर्योदयात् जन्मसमयपर्यन्तमिति उच्यते, तत्र अत्र दृश्यते। तर्हि अयं भागः इष्टसमयः, सूर्योदयात् घटिकात्मकः कालः। अस्माकं पार्श्वे कालः वर्तते, लग्नं नाम क्षेत्रं, कालः क्षेत्रम् इति भिन्नं यद्वयम् वर्तते। केवलं कालः। अत्र कस्य राशेः स्पर्शः अस्मिन् बिन्दौ अविहत्न राशयः चक्रे कथं सन्ति? अत्र एकः राशिः, अग्रिमराशिः, एवं 12 राशयः, संख्या विना दृश्यते इदानीं 12 राशयः सन्ति। संस्थितिः राशीनां पूर्वपूर्वक्रमेण मेषः वृषः, न तु मेषवृषः एवं मेषः वृषः, मेषः उदेति ततः परं वृषस्य मेषवृषः मिथुनकर्कसिंह एवं राशयः भवन्ति। रविः अस्मिन् राशौ वर्तते, सः राशिः अत्र। रविः यद्राशौ सायन रविः, क्वचित् रविः मेषे दृश्यते। इदानीं निरेण रविः ग्रहस्फुटाः साधिताः खलु, मेषराशौ रविः दृश्यते। अयनांशयोजनेन सः रविः वृषभे दृश्येत। सायन रविः अन्यः निरेण रविः न स एव। मया तु उक्तं पूर्वं कथमिति। गणनारम्भस्थानं भिन्नं भवति, अतः तत्र स्थानस्यापि व्यत्यासः भवति। स्थानं तदेव, संख्यायां व्यत्यासः। नाम रविः इतः आरभ्य रविः प्रति अत्र अन्तरं किं तदेव रविस्फुटः इति उच्यते। अयनांशान् योजयित्वा कुर्मः इतः गणना क्रियते, अतः तत्र संख्यासु भेदः भवति। स्फुटरविः सायनरविः अत्र भवति, सः एकस्मिन् राशौ वर्तते। अस्माभिः किं द्रष्टव्यं? सायनरवि उदयबिन्दोः मध्ये कति राशयः सन्ति? इदानीं कालात्मकतया अस्माकं पार्श्वे यदन्तरं वर्तते, इष्टकालः इष्टसमयः अस्माकम् अपेक्षते क्षेत्ररूपेण, किन्तु प्राप्त्यर्थम् इदानीं प्रथमम् अत्र ये राशयः सन्ति ते कालात्मकतया परिणाम्यन्ते, परिवर्तनं तत्र क्रियते। तदर्थं यत्र राशौ रविः वर्तते तत्र रवेः तद्राशौ भोग्यांशः न रवेः पूर्वागतिः, राशीनां प्रत्यग्गतिः। अत्र किं किं वर्तते इति द्रष्टव्यम्। इष्टसमय उदयबिन्दोः मध्ये नाम क्षितिजयोः मध्ये, क्षितिज इष्टसमययोः मध्ये किं किं दृश्यते? रविः यत्र राशौ वर्तते सः राशिः, तदग्रे एकः राशिः, पुनः लग्नराशिः। अधिकतया भवितुमर्हति अस्मिन् उदाहरणे एव। नाम अस्मिन् उदाहरणे क्षितिज रव्यन्तराले रविस्थितराशिः, मध्यस्थितराशिः, पुनः अन्यः राशिः लग्नराशिः। स एव राशिः लग्नं, यतः अत्र क्षितिजस्य स्पर्शः तत्र जातः। किन्तु रविस्थितराशिः पूर्णतया नास्ति, इतः कश्चन भागः। लग्नराशेः अपि पूर्णतया स्थितिः नास्ति। तत्र किं किं वर्तते? रविस्थितराशौ रवेः भोग्यांशाः, रविः पूरां गच्छति, इतः राशेः आरम्भः। यत्र राशौ रविः वर्तते यद्राशौ तत्र राशौ इतः आरभ्य रवेः गमनं, तद्राशौ राशिप्रवेशः तत्र भवति, अत्र राश्यन्तम्। तर्हि एतावत्पर्यन्तं सः आगतवान्। अन्य अंशाः ये सन्ति ते भोग्यांशाः, अग्रे अग्रे भुज्यन्ते, गम्यन्ते। ज्ञातम्? तर्हि रविस्थितराशेः भोग्यांशाः तदग्रिमराशिः, न पृष्ठराशिः, किं पश्यामः पृष्ठे अस्ति, पृष्ठे नास्ति, अग्रिमराशिः। मेषः चेत् वृषः, अग्रिमराशिः। ततः परम् अग्रिमराशयः भवन्ति कदाचित्, बहुत्र तथा भवितुम् अवकाशः अस्ति। पुनः लग्नराशिः, लग्नराशौ अपि लग्नराशेः आरम्भः अत्र, समाप्तिः अत्र। तर्हि अत्र किं भवति?
राशेः आरम्भस्थानात् क्षितिजपर्यन्तम् अत्र अंशाः सन्ति। एते अंशाः भुक्ताः वा भोग्याः? भुक्ताः। लग्नस्य भुक्ताः अंशः लग्नस्य भुक्तांशः अत्र रवेः भोग्यांशः। ज्ञातं वा? तर्हि क्षितिज रव्यन्तराले रवेः भोग्यांशाः, रविस्थितराशौ रवेः भोग्यांशाः, तदग्रिमराशयः, ततः परं लग्नराशेः भुक्तांशाः भवन्ति। अस्माकं पार्श्वे अन्तरं कथं वर्तते? केन रूपेण? समयरूपेण वर्तते। तदर्थम् अस्माभिः किं क्रियते? तदर्थम् अस्माभिः किं क्रियते? अत्र ये अंशाः सन्ति ते कालात्मकतया परिणामिताः क्रियन्ते, कालरूपेण परिवर्तनं प्राप्नुवन्ति, तथा क्रियते। गणितमस्ति। तर्हि अयं कालः लब्धः। अग्रिमराशिः कः? तद्राशेः तद्देशीय उदयमानं साधितम् अथवा साधनीयम्। शृङ्गेरी चेत् साधितं। तर्हि अत्र मध्ये विद्यमानराशेः कालरूपेण लाभः वर्तते। अत्र भुक्तांशाः सन्ति, एतस्यापि कालरूपेण परिवर्तनम् अग्रे क्रियते। करणीयं नास्ति, शिष्यते। करणीयं नास्ति, शिष्यते। नाम इष्टसमयात् लग्नराशेः भोग्यांशः शोध्यन्ते, अग्रिमराशयः शोध्यन्ते, अग्रे तदेव शिष्यते। अत्र कालरूपेण यत् शिष्टं तदग्रे क्षेत्ररूपेण परिणामते। पुनः into 30 तत्र कालरूपेण अस्ति, तत् क्षेत्ररूपेण परिणामते। अत्र शुद्धराशिसङ्ख्यायां, शुद्धराशि अत्र विद्यमानराशिः, तत् राशिसङ्ख्यायाम् अत्र लब्ध अंशादीनां योजनेन इष्टस्थाने इष्टसमये लग्नस्तः लभ्यते। ज्ञातं? ज्ञातं नास्ति, किन्तु कष्टं भवति, इदानीं भोग्यप्रत्यय रवेः भोग्यांशान् आश्रित्य लग्नसाधनं भोग्यप्रकारे लग्नसाधनम्। अत्र भोग्यांशैः साधते। यदि भोग्यप्रकारलग्नं साधितं तर्हि शेषः यः कालात्मकतया अत्र वर्तते तत् क्षेत्ररूपेण परिणमय्य तत्र पूर्वराशि नाम गतराशिः शुद्धराशिः शुद्धराशौ योज्यन्ते अंशादि फलानि योज्यन्ते। तदा इष्टसमये सायनलग्नं भवति। अयनांशयुक्तं लग्नं पुनः अयनांशस्य शोधनेन निर्वेणलग्नं दर्शयति। ज्ञातं? ಮಧ್ಯವರ್ತಿ ಕನ್ನಡ ಹೇಳಿದ್ರೆ ನಮ್ಗೆ ಅವರಿಗೂ ತಪ್ಪು ಹೋಗ್ತದೆ, ನಿಮ್ಗೆ ತಪ್ಪು ಹೋಗ್ತದೆ. ರವಿದು ಟೈಮ್ ಡಿಫರೆನ್ಸ್ ಇದೆಯಲ್ಲ, ಅದು ಭೋಗ್ಯ ಕ್ಷಿತಿಜ, ಇದು ರವಿ ಅಂದ್ರೆ ಇಷ್ಟ ಸಮಯ, ಹುಟ್ಟಿದ ಸಮಯ. ಇವೆರಡರ ಅಂತರದಲ್ಲಿ ನಾವು ಸೂರ್ಯೋದಯಾದಿ ಗಳಿಗೆಗಳು ಅಂತ ಏನ್ ಹೇಳ್ತೇವೆ ಅದಿರ್ತದೆ ಇಲ್ಲಿಗೆ. ನಮಗೆ ಗೊತ್ತಿರೋದು ಮಾತ್ರ. ನಮ್ಗೆ ಲಗ್ನ ಬೇಕು ಹೇಳಿದ್ರೆ ಲಗ್ನ ಕ್ಷೇತ್ರ, ಅದು ಕಾಲ ಮತ್ತೆ ಕ್ಷೇತ್ರ ಅಂತ ಹೇಳಿ. ರಾಶಿ ಅಂಶ ಇತ್ಯಾದಿ ಕ್ಷೇತ್ರಗಳು, ಘಟಿ ವಿಘಟಿ ಎಲ್ಲ ಕಾಲ. ಅದಕ್ಕೋಸ್ಕರ ಏನ್ ಮಾಡ್ತೇವೆ, ಇಲ್ಲಿ ಏನೆಲ್ಲ ಇದೆ ನೋಡ್ಕೊಳ್ತೇವೆ. ಇಷ್ಟ ಸಮಯ ಮತ್ತು ಕ್ಷಿತಿಜದ ಮಧ್ಯೆ ಏನೇನಿದೆ. ಇಲ್ಲೊಂದು ರಾಶಿ, ರವಿ ಇರುವ ರಾಶಿ, ಮತ್ತೆ ಮಧ್ಯದಲ್ಲಿ ಒಂದು ರಾಶಿ, ಇಲ್ಲಿ ಒಂದೇ ರಾಶಿ ಇದೆ, ಅನೇಕ ರಾಶಿಗಳು ಬರ್ಬೋದು. ಮತ್ತೆ ಲಗ್ನವಾಗಿರುವ ರಾಶಿ, ರವಿಸ್ಥಿತ ರಾಶಿಯಲ್ಲಿ ರವಿಗೆ ಪೂರ್ವಗತಿಯಾದ್ರಿಂದಾಗಿ ಈ ಭಾಗಗಳು, ಇದು ಲಗ್ನದ ರಾಶಿಯ ಆರಂಭ, ಇದು ರಾಶಿ ಅಂತ. ರವಿ ಸಾಮಾನ್ಯ ರಾಶಿ ಮಧ್ಯದಲ್ಲಿದ್ದಾನೆ. ಇಷ್ಟು ಭುಕ್ತಾಂಶ ರವಿಗೆ, ಅಂದ್ರೆ ರವಿ ಇಲ್ಲಿಂದ ಪ್ರವೇಶ ಮಾಡಿ ಹೋಗ್ತಾನೆ. ಇಲ್ಲಿ ನೋಡಿ, ಇದು ಮುಂದಿರುವಂತಹದ್ದು ಭೋಗ್ಯಾಂಶಗಳನ್ನ ಕಾಲ ರೂಪದಲ್ಲಿ ತರಲಿಕ್ಕಾಗ್ತದೆ. ನಾವು ಕಾಲವನ್ನು ಮಾಡ್ಕೊಳ್ತೇವೆ. ಮತ್ತೆ ಅಗ್ರಿಮ ರಾಶಿ, ಮುಂದಿರುವ ರಾಶಿಗಳೇನಿದೆ, ಅಗ್ರಿಮ ರಾಶಿ ಅಂದ್ರೆ ಮೇಷ ಆದ್ಮೇಲೆ ವೃಷಭ, ಮುಂದಿನ ರಾಶಿಗಳ ಕಾಲ ನಮ್ಮಲ್ಲಿದೆ. ಅಂದ್ರೆ ಈ ಲಗ್ನಗಳ ಉದಯಮಾನಗಳು ಅಂತ ಮಾಡಿದ್ದೇವೆ, ಮೊನ್ನೆ ಮಾಡಿದ್ದೇವೆ ಶೃಂಗೇರಿಯ ಲಗ್ನಮಾನ, ಅದೇ ಕಾಲದಲ್ಲಿ ಇರುತ್ತೆ. ಹಾಗಾಗಿ ಅದರ ಕಾಲ ಸಿಕ್ಕಿದೆ. ಈಗ ಕ್ಷಿತಿಜದಿಂದ ರವಿ ಪರ್ಯಂತವಾಗಿ ಇಷ್ಟ ಸಮಯ ಅಂತ ತೆಗೆದುಕೊಂಡಿದ್ದೇವೆ. ಆ ಇಷ್ಟ ಸಮಯದಲ್ಲಿ ರವಿಯ ಭೋಗ್ಯಾಂಶಗಳನ್ನು ಕಳಿತೇವೆ. ಮುಂದೆ ಯಾವ ರಾಶಿಗಳನ್ನು ಕಳಲಿಕ್ಕೆ ಬರ್ತದೆ ಎಲ್ಲ ಕಳಿತೇವೆ. ಮತ್ತೆ ಶೇಷ ಉಳಿತದೆ, ಅದು ಈ ಕಾಲದಲ್ಲಿ ಉಳಿತದೆ. ಅಂದ್ರೆ ಲಗ್ನವಾಗಿರುವಂತಹ ರಾಶಿಯ ಭುಕ್ತ ಭಾಗಗಳು ಕಾಲಾತ್ಮಕವಾಗಿ ಕಾಲ ರೂಪದಲ್ಲಿ ಸಿಗ್ತವೆ, ಅಂಶ ರೂಪದಲ್ಲಿ ಬೇಕು ನಮಗೆ. ಅಂದ್ರೆ ಇದು ಲಗ್ನಕ್ಕೆ ಭುಕ್ತ, ಇಲ್ಲಿ ತಾಗಿದ್ರೆ ಭೋಗ್ಯ ಆಗಿದೆ ಅಂತ ಲಗ್ನದ ಭಾಗಗಳು.
ಈ ರಾಶಿ ಲಗ್ನವಾಗಿರೋ ರಾಶಿ ಆರಂಭ ಇದು ಅಂತ್ಯ. ಇದು ಇಲ್ಲಿಗೆ ಬಂದಾಗ ಅದ್ರ ನಿಧಾನಕ್ಕೆ ಭುಕ್ತವಾಗ್ತಾ ಹೋಗ್ತದೆ. ಭುಕ್ತವಾಗುವುದು ಹೇಳಿದ್ರೆ ದಾಟಿ ಹೋಗಿದೆ ಅಂತ. ಇದಿಷ್ಟು ಭುಕ್ತಾಂಶ ಲಗ್ನಕ್ಕೆ, ಇದು ಭೋಗ್ಯಾಂಶ ರವಿಗೆ. ಈ ಭುಕ್ತಾಂಶಗಳನ್ನ, ಭುಕ್ತ ಕಾಲವನ್ನ ನಾವು ಭುಕ್ತಾಂಶವಾಗಿ ಪರಿವರ್ತನೆ ಮಾಡಿಕೊಂಡ್ರೆ ನಮಗೆ ಅಂಶಾದಿ ಲಬ್ಧಿ ಸಿಗ್ತದೆ. ಆ ಅಂಶಾದಿ ಫಲವನ್ನ ಮುಂದೆ ಹಿಂದೆ ಕಳೆದಂತಹ ಶುದ್ಧ ರಾಶಿ, ಹಿಂದೆ ಕಳೆಯಲ್ಪಟ್ಟಂತಹ ರಾಶಿಯ ಸಂಖ್ಯೆಗೆ ಸೇರಿಸಿದರೆ, ಮೇಷವಾದರೆ 1, ವೃಷಭವಾದರೆ 2, ಮಿಥುನವಾದರೆ 3, ಆ ರಾಶಿ ಸಂಖ್ಯೆಗೆ ಸೇರಿಸಿದರೆ ಅಭೀಷ್ಟ ಸಮಯಕ್ಕೆ ಸಾಯುವ ಲಗ್ನ ಸಿಗ್ತದೆ. ಮತ್ತೆ ಅಯನಾಂಶವನ್ನು ಕಳೆದಾಗ ನಿರ್ಯಾಣ ಲಗ್ನ ಸಿಗ್ತದೆ. ಆ ರಾಶಿ ಬೇರೆ, ಇದು ಬೇರೆ. ಈ ರಾಶಿಗಳು ಜನ್ಮ ರಾಶಿ ಹೇಳ್ತೇವೆ ಅದು ಬೇರೆ. ಇಲ್ಲಿ ರಾಶಿ ರವಿಯಿಂದ ಬರೋದಿಲ್ಲ, ಇದು ಲಗ್ನ. एवं भोग्य प्रकार लग्न साधन ज्ञातम् एवं भ्रमः कथमुच्यते? भ्रमः ज्ञातं वा न अग्रे गणितं ज्ञातव्यं। परं क्यान्सल् करणीयं संस्कृतम् एव। कक्षार्थं चिन्ता नास्ति। कन्नड इम्प्रूव् आगತ್ತೆ कणे। मध्ये मध्ये मम विषये किं भवति? रेकॉर्ड होती खलु आम मम फ्रेंड विजयन रेड्डी गारी ज्योतिष 9 years classmate उडुपि तदनन्तरं नाम गेलितवान् सः अत्रैव PhD रेग्युलर् कृतवान् 1 वर्षत्रयं तदनन्तरं गवर्नमेंट कथा इदानीं क्लास्मेट प्रथम तत्र तु even 7 years or 9 years जानन्ति तत् सर्वं जानन्ति खलु एक्सेंट व्यत्यासं एक्सेंट इत्युक्ते तत् प्लेसेस् भवति खलु न उत्तरकर्णाटकायां वदन्ति श्रूर् मध्ये भाषा अस्ति तत् पारकर् मध्ये भिन्ना तत्तु कन्नड भाषा उत्तरकन्नड कुंदापुर होति मंगलूरु यदि अहं कुंदापुर कन्नड भाषा वदामि ಅವ್ರದ್ದು ಕುಂದಾಪುರ ತಸ್ಯಾಪಿ ಕುಂದಾಪುರ ಬ್ರಹ್ಮಾರು ಕುಂದಾಪುರ ಬಟ್ ನಾನು ಅಲ್ಲಿದ್ದ ಕಾರಣ ಅಮ್ಮ ಅಮ್ಮನ ಪಡೆ ಶುದ್ಧ ಕನ್ನಡ ಶುದ್ಧ ಕನ್ನಡ ಇಲ್ಲ ಹಾಗಲ್ಲ ಸರ್, ಪುಸ್ತಕದಲ್ಲಿ ಹೇಳಿದಷ್ಟು ಮಾತ್ರ ಗೊತ್ತಾಗುತ್ತೆ, ಮುಂದಿದ್ದು ಗೊತ್ತಾಗಲ್ಲ. ಬಟ್ स्फुटरविः प्रसयनांशः सायनरविः सायनरविस्फुटः तथा इदानीं तत्र गतभागानां विषये प्रथमतया अस्ति रवेः भुक्तप्रकारस्य साधनं प्रायः न क्रियते इति मया अग्रे उच्यते। गतभोक् सूत्रद्वयमपि मिलित्वा अस्ति।
30 डिग्री माइनस सायन रवे अंशादि भोग्य भागः लग्न साधने इष्ट समय सायनरविः तत्तद्देशीयोदयमानः अपेक्षते तत्तु मया पूर्वं कदापि उक्तं स्यात् इदानीं तु उक्तम् श्रियोदयघ्नाः विहृताः खरामैः सायनरवेः भोग्यभागाः स्वीयोदयघ्नाः स्वीय नाम तत्तद्देशीय तत्तत्प्रदेशीय लेख्यमिति नास्ति पुनः कन्फ्यूजन् नास्ति सायनरविस्थिता राशेः स्वदेशीयोदयमानमिति लिखितं ज्ञायते खलु स्वदेशोदयमानम् विहृताः खरामैः डिग्री सायनरविस्थितराशेः भोग्यकालः यद्यपि भोग्यांशाः सन्ति ते अंशाः कालरूपेण परिणामिताः स्वीयोदयघ्नाः विहृताः खरामैः स्वीयोदयघ्नाः सायनरवेः भोग्यभागाः श्लोके स्वीयोदयघ्नाः खरामैः ख राम खं शून्यं रामाः त्रयः विहृताः भोग्यकालः लभ्यते इति नास्ति लभ्यते राम ಹೇಳಿದ್ರೆ खं शून्य आकाश विशोध्यं घटिकाबलेभ्यः उदयादिष्टकालः माइनस सायन रविस्थिता राशेः भोग्यकालः स्थितराशेः वदति सायन रविस्थितराशेः भोग्यकालः शेषः विशोध्यं घटिकाफलेभ्यः यातैश्यकान् राश्युदयान् ततश्च अग्रे किमस्ति यातैश्यकान् अत्र आरम्भः एवं भवति यदि अपेक्षते एकं सूचयामि तत्र अत्र एकस्मिन्नेव श्लोके भोग्यप्रकारणसाधनं मुक्तप्रकारणसाधनं द्वयमपि उक्तम् अतः अन्वयः तथा कर्तव्यः तात्कालिकरविः सायनभागः कृतः तत्र गत भोग्य श्लोके गत भोग्यभागः स्वीयोदयघ्नाः विहृताः खरामैः लब्धं विशोध्यं घटिकाफलेभ्यः एतावत्पर्यन्तं जातम् ततः परं यातराशयः अत्र शेषः अस्ति खलु शेषात् एतत् तु न लेख्यम् नापेक्षते न अन्वयज्ञानार्थं श्लोकस्य ततः परं क्रमे भेदज्ञानार्थम् अत्रैव भेदः
अत्र भोग्यांशः स्वीकृतः अत्र गतांशः उक्तांशः स्वीक्रियन्ते गतभोग्यभागाः ते कालरूपेण परिणाम्यन्ते गतकालः भोग्यकालः ततः परं शेषः यः लभ्यते तत्र गत नाम मुक्तप्रकारसाधने यातराशयः पूर्वपूर्वराशयः शब्दः मेषराशौ रविः वर्तते इत्युक्ते तत्र मेषराशेः मुक्तकालः शोधितः ततः परं मीनराशिः ततः परं कुम्भराशिः एवं गच्छति पूर्वपूर्वराशयः यातराशयः यात ऐष्यकान् गम्यराशयः भोग्यप्रकारसाधने अग्रिमराशयः शब्दः यादैष्यकान् राश्योदयान् ततश्च शेषं नियग्रामगुणं विभक्तम् अग्रे ज्ञायते अशुद्धराशयोदयेन लब्धम् अत्र अन्ते यल्लभ्यते अशुद्ध शुद्ध अजमुखेषु भेषु हीनं युतम् अन्ते शोधनेन पुनः किञ्चित् गणितं कर्तव्यम् ततः परं यल्लभ्यते मुक्तप्रकारसाधनं कृतं चेत् तत् अशुद्धराशु वियोज्यम् अशुद्धराशु वियोज्यम् अत्र शुद्धराशु वियोज्यम् मुक्तप्रकार भोग्यप्रकरणसाधने शुद्धराशु वियोज्यम् एतत् व्यत्यासः मुक्तप्रकारसाधनं भोग्यप्रकारसाधनम् इत्यत्र व्यत्यासः एतेषु स्थानेषु भवति श्लोके द्वयमपि योजयित्वा सः गतवान् यातयिष्यकान् राश्योदयान् अन्वयः एवं स्वीकर्तव्यः ಶ್ಲೋಕದಲ್ಲಿ ಭುಕ್ತ ಪ್ರಕಾರ ಮತ್ತು ಭೋಗ್ಯ ಪ್ರಕಾರ ಎರಡಕ್ಕೂ ಒಂದೇ ಶ್ಲೋಕವನ್ನು ಮಾಡಿಕೊಂಡು ಆ ಎರಡೂ ವಿಧಿಗಳಲ್ಲಿ ಮಧ್ಯ ಮಧ್ಯೆ ಹೇಳ್ಕೊಂಡು ಬಂದಿದ್ದಾರೆ 4 ಸ್ಥಳಗಳಲ್ಲಿ ವ್ಯತ್ಯಾಸ ಬರುತ್ತೆ अत्र शेषः प्रथमः शेषः इति स्वीकुर्वन्तु तत्र विशेषः अस्मात् तु मैनस् नास्ति अस्मात् यावन्तः अग्रिमाः राशयः शोध्यन्ते अग्रिमाः राशयः शोध्यन्ते ते शोध्याः यदि अत्र स्वदेशीय उदयेन शोध्यन्ति तत् स्वदेशीय उदयमानानि शोध्यानि अग्रिम राशि न शुध्यति शुध्यति इत्यस्य कोऽर्थः शोधयितुं न शक्यते मैनस् कर्तुं न शक्यते अग्रिम राशि न शुध्यति चेत् तत्र शेषः ग्राह्यः पूर्वं किं कृतं लग्नसाधने यः राशिः शोधयितुं न शक्यते सह राशिः लग्नमित्युक्तम् यस्य राशेः शोधनं न भवति सह राशिः लग्नमित्युक्तमासीत् पूर्वस्मिन् ग्रन्थे अत्रापि तथा वक्तुं शक्यते किन्तु क्वचित् सायं लग्नं भवति न तु निरयलग्नं नाम इदानीं उदाहरणे स्पष्टं भवति यः राशिः शोधयितुं न शक्यते तत्तु सायलग्नमिति सत्यमेव तदेव लग्नं निरयनं भवेत् इति नास्ति यरलग्नेन अस्माभिः फलप्रवचनं क्रियते तल्लग्नं तदेव भवेत् इति नास्ति अयनांशविहीनं मैनस् अयनांश निरायण निर्गतः अयनांशः अतः मया तथा लिखितम् यदि अग्रिमराशि शोध्याः ಇದು ನೀರಲ್ಲ ಮೇಡಮ್ ते राशयः शेषः ग्राह्यात् नम्बर स्थापयन्तु शेषः 2 इति न ज्ञायते तथा स्थाप्यते ज्ञायते चिन्तनं शोध्याः यदि अग्रिमराशिः न शुध्यते चेत् यदि अस्ति चेत् पुनः चेत् नापेक्षते यदि अग्रिमराशिः शुध्यति तत्र शेषः ग्राह्यः तर्हि
शेषः शेषं वियद्राम गुणं वियद्राम एतत् नंबर 2 एतत् संख्या नास्ति एक्स्ट्रा संख्या केवलं तत् ज्ञानार्थं वियद्राम वियत् शून्यं रामः त्रयः यद्राम गुणम् अशुद्धराशेः लिखामि सः राशिः अशुद्धराशिः भवति इत्युच्यते अशुद्धराशेः स्वदेशोदयमानम् अशुद्धराशेः स्वदेशोदयमानम् अत्र डिग्री 30 अंशादिफलम् शेषं वियद्रामगुणम् अशुद्धराशेः उदयेन भक्तम् लभ्यते अंशादिफलम् लब्धम् अशुद्ध शुद्ध अजमुख्येषु भेषु यदि भुक्त प्रकार लग्नसाधनं कृतं तर्हि अशुद्धराशु वियोज्यम् यदि भोग्य प्रकार लग्नसाधनं कृतं तर्हि शुद्धराशु योज्यम् इदानीं मेषादि शुद्धराशि संख्या प्लस अंशादिफलम् सायनं लग्नम् लग्नस्फुटः इत्येव सायनं लग्नम् अवश्यते स्वदेशोदयमानम् अंशादिफलम् मेषादि शुद्धराशि संख्या प्लस अंशादिफलम् सायनं लग्नम् सायन लग्ने अयनांशस्य शोधनं कर्तव्यम् माइनस अयनांशाः निरायण लग्नस्फुटः नामलग्नस्फुटः इत्येव एवं भोग्य प्रकार लग्न साधनं क्रियते निरायण लग्नस्फुटः ಇದು ಪ್ಯಾಟರ್ನ್ ಇರುತ್ತಲ್ಲ ನಾವು ಯಾವ ತರ ಪ್ರಿಪೇರ್ ಆಗಬೇಕು ಇದಕ್ಕೆ ಎಕ್ಸಾಮ್ ಒಂದು ಇದು ಕೊಟ್ಟು ಸಾಲ್ವ್ ಮಾಡಲಿಕ್ಕೆ ಹೇಳ್ತಾರೆ ನಮಗೆ परीक्षा कथं भवितुमर्हति कसं प्रिपेर करायचं एक्झाम क्रमः अनुभवस्थात् सर ನಮ್ಮ ಹತ್ರ ಮಾಡ್ತಾರಲ್ಲ ತುಂಬಾ ओपन बुक टेस्ट क्लोज तेव्हा ओपन बुक नसते ओपन बुक नसते अप्लाय करून घेतली आपल्याला येऊन जाणार पडतं कर्नाटक हेल्थ मिनिस्टर अगस्ट मासे भवितुमर्हति पुनः कोरोना अल्वा सर बरोबर अव ಹೇಳಿದಲ್ಲ तन उत्तम कोरोना भवतु किमपि वा भवतु तद् न भवति ऑफलाइन एग्जाम् एव भवति तत्र जानाति तेन उत्तमं यदि भाग्यवशात् तथा भवति भवितुमर्हति न जानामि इतः नास्ति उत्तमम् ऑनलाइन एग्जाम कोरोना इतः परं लेखनं कर्तव्यम् ऑनलाइन ऑफलाइन तदेव ते बरोबर म्हणून ज्ञातं श्वः गच्छति श्वः सायङ्काले गच्छति श्वः न शनिवासरे परश्वः प्रातःकाले
जुलै अल्ल जुलै नास्ति डिसेम्बर् वा जनवरी 7/20 January. फस्ट् कृतम् You first exam. नास्ति वा कोऽपि Physics under two? 7 30/12 क्या भी एक मदन तो कंटिन्यू करणे अग्र पुनः एकं उदाहरणं पुनः प्राप्तं गृहपुटाः सन्ति तद्दिनस्य अत्र न ज्ञायते मिक्स् ಸರ್ ಇಲ್ಲ ನಮಗೆ ಬೇರೆ ಬುಕ್ ಇದೆ ಅಲ್ಲಿ ಇದರಿಲ್ಲ ಇಲ್ಲ इदानीमेव सेपरेट स्टार्ट कृतवती Separate बुक स्टार्ट कृतवती मातापिताकृतवती स्टार्ट करून टाकतो डेट वदतु लब्धं किं लब्धं सर 24 जनवरी 2022 रविस्फुट ಇದೆಯಾ ಹಸ್ತ ನಕ್ಷತ್ರ रविस्फुट ಇದೆಯಾ ಸರ್ ಇದು ತುಂಬಾ ಹಳದಾದ್ರೆ रविस्फुट ಬೇಕು ನನಗೆ ಮೆನ್ಷನ್ ಮಾಡಿ ಘಟಿಕಾ ವಿಘಟಿಕಾ ನಕ್ಷತ್ರ ಇದರಲ್ಲಿ ಏನು ಕೊಟ್ಟಿದ್ದಾರೆ ಬಟ್ ಒಂದು ಮನೆ ಮಾಡಿದ್ರು ಅದನ್ನ ಹೇಳಿ क्या रविस्फुट अस्ति खलु तत् समये अस्ति खलु समयस्य नास्ति ह्यः सायङ्काले प्रातः न ह्यः सायङ्काले इव दिन ಹೇಳಿದ್ರಲ್ಲ ಡೇಟ್ ಹೇಗೆ ಹೇಳಿದ್ರು ಡೇಟ್ ಸೇರಿಸಿ ರವಿಸ್ಫುಟ ದಿನಾಂಕ सौभाग्यमिति चिन्तयति इदानीं आगतं खलु सौभाग्यं न भाग्यम् इदानीम् इदं जाता न दृश्यते स्म इदानीम् आगतं खलु नास्ति इदानीमपि अन्वेषणम् कर्तुं शक्नोति करेण्ट् आगतं 16th March 2022 16 मार्च 2022 रविः ರವಿಸ್ಫುಟ ಅಲ್ಲ रविस्फुट रविस्फुट डेट् खलु रविस्फुटः अಲ್ಲಿದೆಯಲ್ಲ ಮೇಡಮ್ ಅದೇ 11 1 3648 648 हाँ जन्म दिनांक समय आगे जन्म समय उदयादि डेट साಕು घटियಲ್ಲಿದೆಯಲ್ಲ ಗಳಿಗೆ ಬೇಕಲ್ಲ ಮೇಡಮ್ ಇದು ಶುರು ಮಾಡೋದಿಲ್ಲ ಕಾಲೇಜ್ ಶುರು ಆಗಿದೆ ಹಾ 15 3 15 ಅದನ್ನು ಗಳಿಗೆ ಮಾಡಿದ್ದೇವಲ್ಲ ಎಷ್ಟು ಹೇಳಿ 24-22 घटिका 3-15 ಅಲ್ವಾ अयनांशाः 22 51 minutes भोग्य प्रकारेण लग्न साधनं क्रियते तात्कालिक सायन भाग सूर्यः कार्यः तात्कालिक नाम जन्म समयस्य न तु औदैकः लग्न साधनार्थं तत्समये जन्म समये यः रविस्फुटः सः स्वीकर्तव्यः औदैकः इति न तर्हि लग्न रविस्फुटः अस्ति 11/01/36/48 तात्कालिकः रविः तात्कालिकः स्फुटः रविः तत्र अयनांशाः योज्यन्ते अयनांशाः नाम डिग्री कला डिग्री का स्थापनं
22, 51. योजनं कुर्मः प्लस तात्कालिकः सायनरविः तात्कालिकः सायनरविः लब्धः तात्कालिकः सायनभागसूर्यः कार्यः तद्गतभोग्यभागाः यदि भोग्यप्रकारं तत्र साधनं क्रियते तर्हि रवेः भोग्यभागाः साध्यः तदर्थं किं कर्तव्यं नाम अंशाः तद्राशौ नाम तद्राशौ 30 अंशाः अतः 30 माइनस् अहमत्र 28 स्वीकरोमि रवेः भुक्तांशाः अत्र स्फुटे अंशादि विचाराः सन्ति ते गता भुक्ता तर्हि भुक्तांशाः 24, 28 भोग्यांशज्ञानार्थम् एकस्मिन् राशौ 30 अंशाः अतः तैः 6 श्रद्धं 6 कुत्र न 5 अत्र न अत्र विकला अस्ति यत्र लघुमान् इदानीम् अत्र पश्यन्तु इदानीं 24 something अत्र मैक्सिमम 30 अंशस्थाने मैक्सिमम 30 24 अर्धाधिक अत्र योजयितुं न शक्यते प्रोडक्ट् कर्तुं न शक्यते 24 इत्येतत् 30 इत्यस्य अर्धाधिकं वर्तते इत्यतः अत्र 12 राशयः इति स्वीकर्तव्यम् विकला नास्ति इदानीं 59 कलाः सन्ति अत्र पूर्णं कुर्मः एकः कला योजिता तत्र तथा कृत्वा प्राब्लं जातः मैडं कन्फ्यूषन् कलात्रयं योजितम् इदानीं सर्वत्र तथा करोति चन्द्रस्फुटीकरणे तथा कृतमस्माभिः न करणीयमासीत् इदानीं अत्र ऋणं कृतम् एते अंशाः भोग्यांशाः सायनरविः कस्मिन् राशौ वर्तते सायनरविः मीनराशौ मया एतत् न चिन्तितं सायनरविः निरणरविः कदाचित् इति अन्ते न कुम्भराशि अन्ते भूत्वा अग्रे गन्तुं शक्नोति राशिभेदः भवति सायनरविः मीनराशौ वर्तते गतभोग्यभागाः भोग्यांशाः भोग्यभागाः समानाः सायनरविस्थितराशेः उदयेन तत्तद्देशीय उदयेन अत्र शृङ्गेरी जन्मप्रदेशः लिखन्तु शृङ्गेरी जन्मप्रदेशः अत्र योजयामि पूर्वं लेखनीयमासीत् तत्र नाम अत्र शृङ्गगिरौ मीनराशेः उदयमानम् उदयमानं किम् श्रेयोदयघ्नाः विहृताः करामैः किम् अस्ति तदस्ति मीनराशे उदयमानं शृङ्गगिरौ ह्यः कृतम् ह्यः वा परह्यः लग्नमानं साधितम् मया परिस्थितिः भवितुमर्हति
नास्ति तन्नास्ति सत्यमिति वदति 219 न परिस्थितेः विषये उक्तं मया। तत्सत्यं 249 श्रेयोदयघ्नाः विहृताः करामयि रवेः भोग्यांशाः सन्ति पञ्चांशाः 32 कलाः इन्तु स्वीय उदयप्रमाणम् अत्र विघट्यः विहृताः करामयि 30 डिग्री साजात्यम् अपेक्षते पञ्च अंशाः अत्र कलाः सन्ति अतः कलारूपेण परिवर्तनं कृत्वा गणितं क्रियते 5 to 30 332 into negative 30 into 60 ಇದನ್ನ ನಾವು ಕಲೆಯಾಗಿ ಮಾಡ್ಕೊಂಡಿದ್ದೇವೆ 532 ಮತ್ತೆ 30 ಇದು ಗುಣಿಸ್ತಿಲ್ಲ ಗುಣಿಸಿದ್ರು ಆಗ್ತದೆ ಗುಣಿಸದಿದ್ರು ಆಗ್ತದೆ ಅಪವರ್ತನ ಭವತಿ 5 × 60 प्लस 32 चतुर्भिः भवति अष्टवारं त्रिवारम् अत्र 50 पुनः अत्र भवति खलु दशवारं 83 83 into 83 150 इत्यनेन विभज्यते 83 into 83 किम् 6 समीचीनम् समीचीनमित्येव 6400 आगच्छति तदर्थं किम् 400 समीचीनं खलु तर्हि चतुर्वारं 688 अत्र 6 स्वीकर्तुं शक्यते तथापि पञ्चवारं 750 9 3 139 सम्यक् अस्ति समीचीनं अर्धाधिक्यं 46 विहत्यः स्वीक्रियन्ते अर्धाधिक्येन 46 स्त्रियोदयघ्नाः विहृताः करामैः लब्धम् एतल्लब्धम् इति फलं 46 विघट्य लब्धं विशोध्यं घटिकाबलेभ्यः सूर्योदयादिष्टसमयात् अत्र लब्धं विशोध्यम् इष्टसमयः 22 59 खलु 22:59 सूर्योदयादिष्टसमयः पूर्वं लिखितं पश्यन्तु लब्धं विशोध्यम् एतत् लब्धं घटिकाभ्यः विशोध्यं 46 विघट्य अयनांशः इष्टसमयः सूर्योदयादिष्टसमयः अयनांशः उक्तः सूर्योदयेष्टं कृतं लिखितं खलु
24, 22 in 24, 22. अयमिष्टसमयः अत्र 46 विघट्य मीनराशितां दत्तः मीनराशि शोधयामः लब्धं विशोध्यं घटिकाफलेभ्यः ततः परम् इदानीं विशोधनं कृतं यातयिष्यकान् राश्योदयान् गम्यराश्योदयाः शोध्याः गम्यराशिः मेषः ततः वृषः यावत्पर्यन्तं शोधयितुं शक्यते तावत्पर्यन्तं शोधयेत् अत्र विघटिरूपेण वर्तते परिवर्तनं कृत्वा 276 नाम 436 मेषस्य खलु पुनः मेषस्य 249 नाम 409 मेषस्य 27 वा 25 अत्र 90 वृषः ज्ञातं वा पूर्वं लिखितं वर्तते मम मिस्टेक् wrong formula 280 formula तत्र 80 instead of 80 I wrote 8 अतः मम 689 तस्मिन् समये अहं सरिलेन प्राप्नुवती इदानीं इदानीम् अत्र किमिति 236 ಇದನ್ನು ಮಾಡಿದ್ದೇವಲ್ಲ ಇದು ಮಾಡುವಾಗ ನಿನ್ನೆ किमुक्तं लग्नमानमेव तथा कृत्वा लिखितं मया भवती दत्तं वा इंग्लिश् कृतवान् वा तद् भवति इदानीं 436 खलु कम्प्लेण्ट् न करोतु एतत्तु निरेणलग्नमानं जातकप्रकारेण लग्नसाधनार्थम् उक्तं समीचीनं तद्भिन्नम् अत्र सायलग्नमानम् अन्यत् आनीतम् तत्तत्प्रदेशस्य निरेणलग्नमानं भिन्नं तदृष्टमा कुर्वन्तु ह्यः अथवा परह्यः सायङ्काले कृतं खलु लग्नसाधनं लग्नमानसाधनं तत्तत्प्रदेशस्य इति शृङ्गगिरेः लग्नसाधनं कृतं लग्नमानसाधनं पूर्वमपि कृतम् एकवारं तत्सित् एतन्न ಈಗ ಈ ಮೊದಲು ಬರ್ತಗೊಂಡ್ಬಿಟ್ಬಿಡಿ ಈಗ ಒಂದು ಮಾಡಿ ನಿನ್ನೆ ಮೊನ್ನೆ ಕ್ಲಾಸ್ ಮಾಡೋದು ಮಾಡಿದ್ದೇವೆ ಇಲ್ಲೇ ಇದೆಯಲ್ಲ ಇದು ಆದ್ಮೇಲೆ ಬಂದಿರ್ಬೋದು ಅಂತ ಚರಖಂಡ ಆಯ್ತಲ್ಲ ಚರಖಂಡ ಆದ್ಮೇಲೆ ಲಗ್ನಮಾನ ಬರುತ್ತೆ ಚರಖಂಡ ಇಲ್ಲಿದೆ ನೋಡಿ ನೀವು ಬರ್ಕೊಂಡು ನಮಗೆ ಗೊತ್ತಾಗಲ್ಲ ನಿಮ್ಗೆ ಅಲ್ಲ ನೀವು ನಿಮ್ಗೆ ಗೊತ್ತಾಗಲ್ಲ ನನಗೆ ಗೊತ್ತಾಗಲ್ಲ ಅಲ್ಲ ಗೊತ್ತಾಗ ನಾನು ಹುಡುಕಿದ್ದಲ್ಲ ಈಗ ಏನು ಹುಡುಕ್ಬೇಕಂತಾನೆ ಗೊತ್ತಿರ್ಲಿಲ್ಲಲ್ಲ ಅದಕ್ಕೆ ನಾನು ನಿಮಗೆ ಕೇಳಿದ್ದೆ ಮಲಬ್ರಹ್ಮ कक्षा विषय न तया उक्तं मया उक्तं न ज्ञायते मया न ज्ञायते तया उक्तं मया ज्ञायते किन्तु अन्वेषणं मया एव कृतं तया न एवमेव भवति इदानीम् अग्रे कुर्मः किं कुर्मः शक्यते अत्र शोधनं कुर्वन्तु 25 minus 5 and 9 अत्र 6 वृषभः मिथुनम् अग्रिमराशयः शोधयन्तु
20 means 513. अत्र विघटिका रूपेण वर्तते तत् परिवर्त्य वक्तव्यं कर्कराशि 333 means 533. अग्रे कर्कराशि सिंहराशि सिंहः 522 सम्यक् खलु दृष्टात् मा कुर्वन्तु स्वयं कुर्वन्तु पठितोषः भवितुमर्हन्ति न शुध्यति सिंहः सिंहः न शुध्यति अतः सिंहराशि लग्नम् इति नास्ति सिंहराशि सायन लग्नं तन्नास्ति शेषः अयमेव यादयिष्यकान् राश्युदयान् ततः ततः परं गम्यराशयः यावत्पर्यन्तं शोधयितुं शक्यन्ते ते शोध्याः शोधिताः तत्र अग्रिमराशिः सिंहः शोधयितुं न शक्यते सिंहराशिः अशुद्धराशिः लिखामः सिंहः अशुद्धराशिः भोग्यप्रकारलग्नसाधने शुद्धराशिः कः इति अपेक्षते भूतप्रकारलग्नसाधने अशुद्धराशिः कः इति अपेक्षते सिंहः अशुद्धराशिः शेषः अत्र वर्तते शेषं वियद्रामगुणम् अशुद्धराशेः उदयेन भक्तम् अशुद्धराशिः सिंहः सिंहस्य उदयमानं 522 अत्र डिग्री घटी विघटी पुनः घटी विघटी 4 into 60 243 into 30 divided by 322 ज्ञातम् 732 शेषं वियद्रामगुणम् अशुद्धराशेः उदयेन विभक्तम् तदेव श्लोकः अशुद्धराशि सिंहराशि सिंहराशि उदयमानं तेन 30 गुणित शेषं विभजते तत्र अंशादिफलं लभ्यते अंशः कलाः विकलाः तर्हि 0 9 12 7 प्रथमम् अंशः लभ्यते द्विवारं पुनः द्विवारमेव अंशः लब्धः तर्हि 602 खलु इंटू 60 अग्रे कलाः ज्ञेयाः अतः 36 12 322 विभज्यते त्रिवारं भवति 6 6 9 चतुर्वारं वा द्विवारम् अष्टवारम् अत्र कलाः लब्धाः यदि विकलाः अपेक्षन्ते इन्टु 60 द्विवारं
644 खलु द्विवारं किं लभ्यते द्विवारमेव शोधयामः तर्हि 644 1000 शिष्यते पुनः त्रिवारं भवति त्रिवारं चेत् 966 इदानीं किं लब्धम् अंशादिफलं 22 डिग्री 38 कलाः 23 विकलाः शेषं यद्रामगुणं विभक्तम् अशुद्धराशेः उदयेन विभक्तं चेत् शेषम् अंशादिफलम् इदं लब्धम् अशुद्ध शुद्ध अजमुखेषु धेषु हीनं युतम् भुक्तप्रकारं चेत् अशुद्धराशु योज्यम् भोग्यप्रकारलग्नसाधनं चेत् शुद्धराशु योज्यम् शुद्धराशिः कः कर्कः सिंहराशि अशुद्धराशिः तत्पूर्वराशि भोग्यप्रकारेण लग्नसाधने अशुद्धराशौ शुद्धराशौ लब्धं योज्यम् शुद्धराशिः कर्कः ज्ञातं वा शुद्धराशिः कर्कः संख्या मेषादितः भवति तर्हि राशिस्थाने 400000 अत्र अंशादिफलं 22 38 23 योज्यं तथैव किमपि नास्ति इदं सायनं लग्नम् संख्या मेषादियाಗಿ कर्कराशि ಅಂತ ಹೇಳಿದ್ರೆ ಎಷ್ಟು ಅಂತ सायन लग्नं लब्धं 4 22 38 23 माइनस अयनांशः अयनांशः 22 51 23 अत्र 7 4 21 21 अस्ति शोधयितुं न शक्यते इतः 30 गच्छति 51 minus 22 51 29 3 निरयण लग्नस्फुटः अभीष्ट समये अभीष्ट देशे लग्नमिदं नाम कर्काटकराशेः अन्तिमः अंशः कोऽपि गतः अन्तिमांशेऽपि केचन भागाः कलाः गताः इति लग्नसाधनम् एवं कर्तव्यम् एकः प्रकारः भोग्यप्रकारेण एवं भवति विलम्बः जातः सः तु गच्छति एकं कक्षायां भवति ज्ञातं वा अत्र पश्यन्तु सायनलग्नम् अग्रिमराशौ हिरण्यलग्नं वृषराशौ भेदः भवति अतः तदेव शोधयितुं या राशिः शोधयितुं न शक्यते स एव राशिलग्नम् इति नास्ति भिन्नम्